नमः सर्वेभ्यः। भवतां सर्वेषां स्वागतमत्र। मम MA संस्कृतस्य चतुर्थसत्रस्य भागत्वेन मया कश्चन विशेषविषयः गृहीत्वा तस्मिन् विषये व्याख्यानं कर्तव्यमिति वर्तते। अतः मया चितः विषयः विदुरनीतिः इति। आदौ मङ्गलाचरणं कृत्वा विषये प्रविशामः। दिक्कालात् अनवच्छिन्नानन्तचिन्मात्रमूर्तये स्वानुभूत्येकमानाय नमः शान्ताय तेजसे सपायात् असुरवधूहृदयावसादः पादो हरेः कुवलयामलखड्गनीलः यः प्रोज्यतस्त्रिभुवनक्रमणेरराज वैढूर्यसङ्क्रम इवाम्बरसागरस्य श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादं शङ्करं लोकशङ्करम्। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। नारायणसमारम्भां व्यासशङ्करमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। अस्तु, तर्हि इदानीम् आदौ विदुरः कः इति जानीमः। तदनन्तरं विदुरनीतिं प्रविशामः वयं। महाभारतं तु सर्वे जानन्ति। व्यासेन ग्रथितमस्ति महाभारतं। महाभारतकथा अपि सर्वे जानन्ति। पाण्डवाः कौरवाः सन्ति तत्र। पाण्डवाः पाण्डुराजस्य पुत्राः, कौरवाः धृतराष्ट्रस्य पुत्राः। तेषां मध्ये राज्यस्य विषये विवादः सञ्जातः। सः विवादः युद्धपर्यन्तं गच्छति इति सर्वे जानन्ति। तत्र कश्चन वर्तते यः युद्धं नेच्छति, सः एव विदुरः। सः सदा धर्मपक्षे एव स्थित्वा अधर्मस्य खण्डनं करोति। सः कः इत्युक्ते पाण्डुधृतराष्ट्रयोः कनिष्ठभ्राता, दासीपुत्रः च। किन्तु सः महान् पण्डितः, बुद्धिमान् च आसीत्। पाण्डुराजस्य मरणानन्तरं यथा धृतराष्ट्रः राजा भवति तथा विदुरः तस्य मन्त्री भवति। सः एव विदुरः। तर्हि विदुरनीतिः महाभारते कुत्र अस्ति, तस्य माहात्म्यं किम् इति इत्यपि आदौ जानीमः। महाभारते 18 पर्वाणि सन्ति इति वयं जानीमः। तत्र उद्योगपर्वम् इति अन्यतमपर्वं वर्तते। तस्मिन् पर्वे प्रजागर नाम उपपर्वं वर्तते। प्रजागरपर्वे 8 अध्यायेषु विस्तृतरूपेण अस्ति इयं विदुरनीतिः। 600 श्लोकानां समाहारः इयं विदुरनीतिः। तत्र राजनीति, कुटुम्ब, समाज, व्यक्तिसम्बन्धाः विषयाः बहवः विद्यन्ते। अपि च मनुष्याणां कृते आवश्यकाः सर्वे आदर्शाः अपि अत्र उपलभ्यन्ते। अद्यत्वे अपि विदुरनीतेः माहात्म्यं वर्तते एव। आचन्द्रतारार्कं तिष्ठति विदुरनीतिः। यावान् कालः मनुष्याः जीवन्ति भूमौ तावान् कालः विदुरनीतेः आवश्यकता वर्तते एव। तादृशविचाराः सन्ति विदुरनीतौ। यदि विदुरनीतिः समग्रे प्रपञ्चे पाठ्यते तर्हि भारतदेशस्य संस्कृतेः माहात्म्यं किं, युगेभ्यः प्रागेव अस्माकं विचारधारा का इति सर्वैः ज्ञायते। तदा पाश्चात्यबुद्धिमन्तः अपि अङ्गीकुर्वन्ति एव यत् वयं सर्वे आर्षविज्ञानस्य पुरतः अद्यापि शिष्याः एव इति। इदानीं विदुरनीतेः सन्दर्भः
कः इति वयं ज्ञास्यामः। महाभारते अरण्य अज्ञातवासौ समाप्य पाण्डवाः तेषां राज्यं पुनः प्राप्तुं प्रयत्नशीलाः भवन्ति। तस्मिन् सन्दर्भे कुटिलः धृतराष्ट्रः पुत्रमोहेन सञ्जयं पाण्डवानां प्रति दूतरूपेण प्रेषयति। तदा शान्तिकामः युधिष्ठिरः सञ्जयं वदति, अस्माकं कृते 5 नगराणि नाम अविस्थलं, वृकस्थलं, माकन्दी, वारणावतं, यत्किमपि अन्यं नगरं, तानि 5 नगराणि पर्याप्तानि भवन्ति। तैः वयं तृप्ताः भवामः इति। यदि नगराणि दातुं नेच्छन्ति तर्हि न्यूनं 5 ग्रामाः दातव्याः इति। ग्रामैः अपि वयं तृप्ताः भवामः इति धर्मराजः वदति। वयमपि शान्तिम् एव इच्छामः इति च धर्मराजः वदति। तत्र सः वदति, अलमेव शाम्यास्मि तथा युद्धाय सञ्जय इति। नाम अहं शान्तायै समर्थः अपि च युद्धाय अपि समर्थः इति। धर्मार्थयोः अलं च अहं मृदवे दारुणाय च इत्यपि वदति। नाम धर्मार्थयोः कृते अहं मृदुमार्गम् अनुसरामि, दारुणमार्गम् अपि अनुसर्तुं समर्थः अस्मि इत्यपि वदति युधिष्ठिरः। तत् सन्देशं गृहीत्वा सञ्जयः हस्तिनापुरं रात्रौ प्राप्य धृतराष्ट्रस्य अन्तःपुरं गत्वा तं निन्दयति। भोः महाराज, एतावत्पर्यन्तं त्वं तव पुत्राणां समर्थनं कुर्वन् आर्यावर्तनमार्गं त्यक्त्वा विरुद्धाचरणम् अन्यायाचरणम् एव कृतवान्। इदानीमपि पाण्डवेभ्यः राज्यं दातुं नेच्छसि। एतेन चिन्तनेन इहलोके परलोके च दुर्गतिम् एव प्राप्स्यसि। इहलोके निन्दाः, परलोके तु नरकं च प्राप्स्यसि। एवं रीत्या सञ्जयः धृतराष्ट्रं निन्दयति। एतानि निन्दावचनानि श्रुत्वा आतुरः धृतराष्ट्रः सञ्जयं पृच्छति, पाण्डवाः किमुक्तवन्तः भोः इति आदौ उच्यताम् इति। तदा सञ्जयः वदति, इदानीम् अहं प्रयाणात् श्रान्तः अस्मि, श्वः सभायां वदिष्यामि इत्युक्त्वा ततः निर्गच्छति। प्रातः पर्यन्तं स्थातुम् अशक्तः आतुरः धृतराष्ट्रः तस्य भ्रातरं विदुरम् आह्वयति तेन सह भाषितुं। यदा विदुरः आगच्छति तदा धृतराष्ट्रः विदुरं वदति, सञ्जयस्य वचनानि श्रुत्वा मम मनःशान्तिः नष्टा जाता, अतः एव भवन्तम् आहूतवान्, किञ्चित् मत्कृते धर्मोपदेशं करोतु इति तं प्रार्थयति धृतराष्ट्रः। तस्मिन् सन्दर्भे यानि वचनानि विदुरेण प्रोक्तानि तानि एव विदुरनीतिः इति नाम्ना प्रसिद्धा जाता। विदुरनीतौ तु सर्वे धर्माः उच्यन्ते, विशिष्य व्यवहारे जीवनं कथं भवेत् इति उच्यते। तत् सुस्पष्टं दृश्यते एव तत्र। स्त्री पुरुष सर्ववर्णाः सर्ववृत्तिकाः तेषां व्यवहारः कथम्, अपि च राजानां व्यवहारः कथम् इति दृश्यते। राजानः नाम अत्र न केवलं पालकाः, अपि च ये निर्वहणं नाम एड्मिनिस्ट्रेशन् इति वदामः किल कुर्वन्ति, ते सर्वे अपि पालकाः एव। तेषां व्यवहारः कथम् इति तत्र दृश्यते। आङ्ग्लभाषायां मैनेज्मेंट् स्किल्स् इति वदामः किल, तत्सर्वमपि विदुरनीतौ वर्तते एव। अहं नीतिः इति वदन्नस्मि, तर्हि आदौ नीतिः नाम का इति वक्तव्यं भवति। नीतिः नाम नीयते, व्यवस्थाप्यते,
स्वेषु स्वेषु सदाचारेषु लोकः यया सा नीतिः इत्युच्यते। वयं तु अत्र विदुरनीतिं स्वीकृतवन्तः, किन्तु समग्रे महाभारते तु पादे पादे बह्व्यः नीतयः दृश्यन्ते। महाभारतं तु आसान्तं धर्माणां राशिः एव। विदुरनीतिम् अपि समग्रं द्रष्टुं वयं न शक्नुमः, यतोहि कालपरिमितिः अस्ति इत्यतः यावत् शक्यं तावत् मुख्यश्लोकान् स्वीकृत्य तेषाम् अर्थम् अवगन्तुं प्रयतामहे। विदुरः नीतिं कथं बोधयति इत्युक्ते सः कुत्रापि अहमेव वदामि इति न वदति। एषः ज्ञातव्यः अंशः। सः वदति कदाचित् भगवान् दत्तात्रेयः एवम् उक्तवान्, प्रह्लादः एवम् उक्तवान्, मनुः एवम् उक्तवान् इति रीत्या विविधवृत्तान्तान् दर्शयन् वदति। किमर्थमित्युक्ते धर्मं बोधयितुं परम्परा, सम्प्रदायः, शास्त्रप्रमाणं च आवश्यकम् इति सः सम्यक् जानाति। अतः एव तस्य वाक्ये प्रभावः वर्तते एव अद्यत्वे अपि। प्रारम्भे विदुरनीतौ सः पण्डितः कः इति वदति, अनन्तरं मूर्खपद्धतिं वर्णयति। अत्र पण्डितः नाम यः शास्त्रेषु निष्णातः सः न। अत्र पण्डितः नाम बुद्धिमान् इति स्वीकर्तव्यं। पण्डितानां लक्षणानि कानि, मूढानां लक्षणानि कानि इति आदौ वदति विदुरः। तानि लक्षणानि अस्मासु सन्ति वा न वा इति विचारः करणीयः। यदि सन्ति चेत् तानि वर्धयितुं प्रयत्नः करणीयः, यदि न सन्ति चेत् तानि आनयितुं प्रयत्नः करणीयः। यदि तादृशः प्रयत्नः न क्रियते चेत् विदुरनीतिं ज्ञात्वा अपि प्रयोजनं न सिद्ध्यति एव इति मे मतं वर्तते। तर्हि आदौ पण्डितः कः इति ज्ञास्यामः। निषेवते प्रशस्तानि निन्दितानि न सेवते, अनास्तिकः श्रद्धाधान एतत् पण्डितलक्षणम्। अत्र अन्वयः यः प्रशस्तानि निषेवते, अत्र यः अध्याहारः करणीयः। प्रशस्तानि निषेवते, निन्दितानि न सेवते, अनास्तिकः श्रद्धादानः एतत् पण्डितलक्षणम् इति। पण्डितः श्रेष्ठकार्याणि करोति, अपि च यानि कार्याणि ज्येष्ठाः शास्त्राणि च निन्दन्ति तानि कार्याणि न कदापि करोति एव। अपि च सः नास्तिकः न भवति इत्यपि अत्र श्लोके उक्तम्। शास्त्रवाक्येषु यस्य विश्वासः न भवति, भगवद् अस्तित्वं यः न विश्वसति, सः नास्तिकः भवति। पण्डितः नास्तिकः कदापि न भवति इति। पण्डितः शास्त्रवाक्येषु सर्वदा प्रमाणबुद्धिं दर्शयति इति अस्य श्लोकस्य तात्पर्यं वर्तते। अग्रे गच्छामः। अग्रिमः श्लोकः वर्तते, क्रोधो हर्षश्च दर्पश्च हि स्तम्भो मन्यमानिता यमर्थात् न अपकर्षन्ति स वै पण्डित उच्यते। अस्मिन् श्लोके ये गुणाः कर्तव्यकर्मणः जनान् विमुखान् कुर्वन्ति ते गुणाः विदुरेण प्रोक्ताः वर्तन्ते। ते के इत्युक्ते क्रोधः, क्रोधः नाम कोपः, हर्षः नाम प्रमोदः, दर्पः नाम अभिमानः, लज्जा जाड्यं च, स्तम्भः नाम जाड्यम् इत्युक्ते यस्य एते गुणाः भवन्ति सः
पुरुषार्थान् साधयितुं न शक्नोति, सः पंडितः भवितुं नार्हति इति। यः एतान् त्यजति तस्य अभ्युन्नतिः निश्चिता भवति, सः एव पंडितः भवति। अतः एते दुर्गुणाः त्यक्तव्याः इति सन्देशः अस्य श्लोकस्य। अग्रे गच्छामः। अग्रिमः श्लोकः। यस्य कृत्यं न जानन्ति मंत्रं वा मंत्रितं परे, कृतमेवास्य जानन्ति सः वै पंडित उच्यते। अन्वयः पश्यामः। यस्य परे कृत्यं मंत्रितं मंत्रं वा न जानन्ति तु अस्य कृतम् एव जानन्ति सः वै पंडितः उच्यते। पंडितस्य यत्किमपि कार्यं भवेत् तत् कार्यं वा कथं तत् कार्यं क्रियते इति वा अन्ये न जानन्ति एव। नाम सः तस्य विषये पटाटोपं न करोति, कमपि अनुक्त्वा सः एकाग्रतया लक्ष्यं साधयति। केचन भवन्ति, वयं लोके पश्यामः, कार्यस्य आरम्भात् पूर्वमेव बहु आर्भाटं कुर्वन्ति, सर्वान् वदन्ति किं कुर्वन्ति कथं कुर्वन्ति इति च, स्वसामर्थ्यं प्रशंसयन्ति, अन्ते कार्यमेव न सिद्ध्यति। किन्तु पंडिताः तादृशाः न भवन्ति। मनसा चिन्तितं कर्म वचसा न प्रकाशयेत् इति वदन्ति किल, तादृशाः भवन्ति पंडिताः। केवलं तेषां सुसम्पन्नं सफलमेव कार्यम् अन्ये पश्यन्ति इति अस्य श्लोकस्य तात्पर्यं वर्तते। अग्रे। यस्य कृत्यं न विघ्नन्ति शीतमुष्णं भयं रतिः, समृद्धिर् असमृद्धिर्वा स वै पंडित उच्यते। अन्वयः। यस्य कृत्यं शीतम् उष्णं भयं रतिः समृद्धिः असमृद्धिः वा न विघ्नन्ति स वै पंडितः उच्यते इति। यस्य करणीयं कर्तव्यकर्म शीतं वा उष्णं वा भयं वा अनुरागः वा संपत्तिः वा दारिद्र्यं वा विनाशितुं न शक्नुवन्ति स एव पंडितः। वयं लोके काञ्चन पश्यामः, कर्माचरणाय यदि प्रतिकूलपरिस्थितयः सन्ति चेत् ते कार्यमेव त्यजन्ति। ते प्रतिकूलपरिस्थितयः नाम ते वदन्ति उष्णमधिकमस्ति अथवा शैत्यमधिकं जातम् अतः कर्तुं न शक्तवान् इति वदति। नाम असमर्थतां गोपयन् कुकारणानि दर्शयति। तादृशाः भवन्ति जनाः लोके। पंडितान् प्रतिकूलपरिस्थितयः कर्तव्यविमूढां कर्तुं न शक्नुवन्ति इति अस्मिन् श्लोके वर्तते। एकवारं तेषां लक्ष्यं किम् इति निश्चितं चेत् लक्ष्यसाधनपर्यन्तं ते कार्यं न त्यजन्ति। तादृशाः भवन्ति पंडिताः इति अस्य श्लोकस्य तात्पर्यम्। अग्रे गच्छामः। अग्रिमः श्लोकः। यथाशक्ति चिकीर्षन्ति यथाशक्ति च कुर्वते न किंचित् अवमन्यन्ते पंडिताः भरतर्षभा। अन्वयः। पंडितबुद्धयः नराः यथाशक्ति चिकीर्षन्ति च यथाशक्ति कुर्वते किंचित् कार्यं न अवमन्यन्ते इति। पंडिताः यत्किमपि कार्यं स्वीकरणीयं चेत् कार्यं सफलं कर्तुं तेषां शक्तिः अस्ति वा नास्ति वा इति सम्यक् ज्ञात्वा एव कार्यम् आरभन्ते। ते यथाशक्ति कार्यं कर्तुम् इच्छन्ति, यथा बलं कार्यं कुर्वन्ति एव। कार्याचरणसमये किमपि वस्तुजातं ते न तिरस्कुर्वन्ति,
नाम यदि आङ्ग्लभाषायां वदामः चेत् they carefully assess their capabilities and limitations. Selecting tasks, they are confident that they can complete. So they approach every task with keen attention, evaluating its pros and cons without dismissing anything as insignificant. वयं कार्यालयेषु वा अन्यत्र वा अनेकान् पश्यामः ये स्वशक्तिम् अज्ञात्वा कार्याणि स्वीकुर्वन्ति. तानि कार्याणि कर्तुं ते असमर्थाः एव. अन्ततो गत्वा ते कार्याणि असम्पूर्णानि एव कुर्वन्ति. पराजिताः विफलाः भवन्ति च. तेषु ये विश्वासं कृतवन्तः तानपि वैफल्यं नयन्ति. लूस् लूस् सिट्युयेशन् इति वदामः किल. पण्डिताः तु तादृशाः न भवन्ति इति श्लोकस्य तात्पर्यम्. अग्रे गच्छामः. अग्रिमः श्लोकः न अप्राप्यम् अभिवाञ्छन्ति नष्टं नेच्छन्ति शोचितुम् आपत्सु च न मुह्यन्ति नराः पण्डितबुद्धयः. यदि अन्वयः पश्यामः तर्हि पण्डितबुद्धयः नराः अप्राप्यं न अभिवाञ्छन्ति नष्टं शोचितुं न इच्छन्ति आपत्सु न मुह्यन्ति इति. नाम यदि प्राप्तुं दुर्लभः विषयः अस्ति चेत् तं न इच्छन्ति एव पण्डिताः. यदि प्राप्तुमेव दुर्लभः चेत् किमर्थं तत्र पुनः प्रयत्नः. प्राप्तुं दुर्लभमिति ज्ञात्वा अपि प्रयत्नं करोति चेत् ते मूढाः भवन्ति, न तु पण्डिताः. किमपि विनष्टं नाम प्रयत्ने कृते अपि अप्राप्तं चेत् तस्मिन् विषये ते चिन्तामग्नाः न भवन्ति. नाम दे मूव् आन्, दे डु नाट् लुक् बैक्. अन्यं कार्यं प्रति गच्छन्ति एव. विपत्सु तु ते तेषां धैर्यं न त्यजन्ति. आङ्ग्लभाषायां वदामः when going gets tough, the tough gets going इति. तदा भवन्ति पण्डिताः. अग्रिमः श्लोकः निश्चित्य यः प्रक्रमते नान्तर्वसति कर्मणः अवन्ध्यकालो वश्यात्मा स वै पंडित उच्यते. अन्वयः यः निश्चित्य प्रक्रमते किंच कर्मणः अंतर्वसति यश्च अवन्ध्यकालः वश्यात्मा स वै पंडितः उच्यते. अत्र श्लोके पंडितस्य चत्वारि लक्षणानि उक्तानि. निश्चित्य प्रक्रमते नाम ते सम्यक् निश्चित्य विचार्य एव कार्यम् आरभन्ते. न अंतर्वसति नाम आरब्धं कार्यं मध्ये न त्यजन्ति. अवन्ध्यकालः नाम कालं व्यर्थं न कुर्वन्ति. वश्यात्मा मनसः निग्रहं कुर्वन्ति नाम लक्ष्यसाधनपर्यन्तं तेषां मनः इतस्ततः न धावति. लक्ष्ये एव तेषां दृष्टिः भवति इति. विवेकानन्दः वदति किल अवेक् अरैस् एंड स्टॉप नॉट टिल द गोल इज रीच्ड इति. तादृशाः भवन्ति पंडिताः. एतावत् पर्यन्तं पंडितस्य लक्षणानि कानि अथवा पंडितः कः इति विवरेण प्रोक्तं वर्तते. इदानीं मूर्खलक्षणानि वर्ण्यन्ते विवरेण. तानपि वयं पश्यामः. अश्रुतश्च समुन्नद्धो दरिद्रश्च महामनाः अर्थांश्च अकर्मणा प्रेप्सुर्मूढ इत्युच्यते बुधैः. अन्वयः अश्रुतः च समुन्नद्धः दरिद्रश्च महामनाः अकर्मणा च अर्थात् प्रेप्सुः बुधैः मूढः इति उच्यते. नाम यस्य शास्त्रज्ञानं न भवति नाम शास्त्रस्य अध्ययनं न करोति किन्तु गर्वितः भवति.
बहुत्र विशिष्य दूरदर्शन्यां बह्व्यः चर्चाः वयं पश्यन्तः स्मः अद्यत्वे। यद्यपि ज्योतिषं वा वेदाः वा न जानन्ति, चर्चाः आगत्य तान् शास्त्रान् निन्दन्ति। ते एव मूढजनाः। पुनश्च कामान् पूरयितुं धनं वा अवकाशः वा नास्ति चेदपि इच्छाः तु बहवः भवन्ति। यत्किमपि साधयितुं वञ्चनमार्गमेव स्वीकुर्वन्ति, ऋजुमार्गेण न गच्छन्ति। लोके बहवः तादृशाः जनाः दृश्यन्ते। अन्यान् वञ्चयित्वा एव तेषां कार्यं साधयन्ति। अतः ते भवन्ति मूढाः इति अस्य श्लोकस्य तात्पर्यम्। पुनः स्वमर्थं यः परित्यज्य परार्थमनुतिष्ठति मिथ्या आचरति मित्रार्थे यश्च मूढः स उच्यते। अन्वयः यः स्वम् अर्थं परित्यज्य परार्थम् अनुतिष्ठति यश्च मित्रार्थे मिथ्या आचरति सः मूढः उच्यते इति अन्वयः। पश्यन्तु, केचन जनाः भवन्ति, ते स्वकार्याणि त्यक्त्वा अन्येषां कार्याणि कर्तुं वृथा एव उद्युक्ताः भवन्ति। लोके बहवः तादृशाः जनाः भवन्ति एव, वयं पश्यन्तः स्मः। आदौ स्वकार्यं करणीयं किल, स्वकार्यं कर्तुं ते समर्थाः न भवन्ति, किन्तु अन्येषां कार्यं कर्तुं तु उद्युक्ताः भवन्ति। पुनः यदि मित्रस्य कार्यं भवति तस्मिन् कार्ये कपटं कुर्वन्ति, मित्रं वञ्चयन्ति च। तादृशाः जनाः भवन्ति मूढाः इति अस्य श्लोकस्य तात्पर्यम्। अग्रे गच्छामः। अकामान् कामयति यः काम्यानान् परित्यजेत् बलवन्तं च यो द्वेष्टि तामाहुर्मूढचेतसम्। अन्वयः यः अकामान् कामयति काम्यमानान् च परित्यजेत् यः बलवन्तं द्वेष्टि तं मूढचेतसम् आहुः। नाम यः योग्यानि वस्तूनि वा योग्यान् विषयान् वा न कामयति, केवलम् अयोग्यानि वस्तूनि वा अयोग्यान् विषयान् वा एव अभिवाञ्छति, सः एव मूढः इति तात्पर्यम्। अग्रे संसारयति कृत्यानि सर्वत्र विचिकित्सते चिरं करोति क्षिप्रार्धे समूढो भरतर्षभ। अन्वयः हे भरतर्षभ, यः कृत्यानि संसारयति परन्तु सर्वत्र विचिकित्सते, परन्तु अत्र अध्याहारः, क्षिप्रार्धं चिरं करोति सः मूढः इत्युच्यते इति अन्वयः। वयं पश्यन्तु, कार्यालयेषु बहुत्र वयं पश्यामः, केचन आङ्ग्लभाषायां वदामः किल मैक्रो मैनेजर्स्, ते भवन्ति कार्यालयेषु। ते कार्यं तु अन्येभ्यः ददति, किन्तु ते सदा संशयशीलाः एव भवन्ति। अन्येषु विश्वासमेव ते न कुर्वन्ति। प्रतिक्षणं स्टेटस् किम् इति पृच्छन्तः गच्छन्ति। तदा कार्याचारिणः स्वगतं वदन्ति, भोः विश्वासः एव नास्ति चेत् किमर्थं दातव्यं कार्यं, स्वयं कुर्यात् किल इति। अतः तादृशाः भवन्ति मूढाः इति अस्य श्लोकस्य तात्पर्यम्। अतः मैक्रो मैनेजर्स् न भवन्तु भवन्तः। अस्तु, तर्हि अग्रे गच्छामः। अनाहूतः प्रविशति अपृष्टो बहुभाषते अविश्वस्तं
विश्वसिति मूढचेता नराधमः। अन्वयः मूढचेताः नराधमः अनाहूतः प्रविशति, अपृष्टः बहुभाषते, अविश्वस्ते विश्वसिति। अर्थः तु सुलभमेव। नराधमः अथवा नराधमः कः इत्युक्ते नीचः पुरुषः, अनाहूतः अनाकारितः सनपि प्रविशति, परगृहं प्रविशति, अनाहूतः अपि, अपृष्टः अपि बहु भाषते, निरर्धकं बहु भाषते सः अपृष्टः अपि, किञ्च अविश्वस्ते कुलशीले नाम अज्ञातकुलशीले नाम विश्वास अनर्हे विश्वसिति सः विश्वासं करोति तस्मिन्। एतत् मूढलक्षणम् इति अस्य श्लोकस्य अर्थः। आङ्ग्लभाषायां वदामः चेत् fools are those who intrude uninvited, offer unsolicited advice and place trust in not so trustworthy people. So एते भवन्ति नराधमाः इति अस्य श्लोकस्य तात्पर्यम्। अत्र अस्मिन् श्लोके राजनीतिः उच्यते। एतावत्पर्यन्तं पण्डितलक्षणानि कानि, मूर्खलक्षणानि कानि, अथवा पण्डितः कः मूर्खः कः इति विजुरेण वर्णितम्। इदानीं राजनीतिः उच्यते तेन। एकया द्वे विनिश्चित्य त्रींश्चतुर्भि वशे कुरु, पञ्च जित्वा विदित्वा षट् सप्त हित्वा सुखी भव। अन्वयः एकया द्वे विनिश्चित्य चतुर्भिः त्रीन् च वशे कुरु, पञ्च जित्वा षट् विदित्वा सप्त हित्वा सुखी भव इति। अयं तु बहु चमत्कारः श्लोकः। नाम किं वदति अत्र? एकया द्वे विनिश्चित्य नाम किं? नाम एकया नाम बुद्ध्या कार्यं किम् अकार्यं किम् इति सम्यक् विचार्य त्रीन् चतुर्भिः वशे कुरु, त्रीन् वशीकुरु चतुर्भिः। त्रीन् नाम मित्र दाशी अशत्रुंश्च वशीकुरु। काभिः? चतुर्भिः। ते के? साम दान दण्ड वेदैर् उपायैः वशीकुरु इति। पुनः पञ्च जित्वा नाम पञ्च ज्ञानेन्द्रियाणि जित्वा, षड् विदित्वा नाम संधि विग्रह यान आसन द्वैधीभाव समाश्रय आख्यान् षट् गुणान्, ते षड्गुणाः भवन्ति, तान् गुणान् विदित्वा सप्त हित्वा। ते के? कामिनी, द्यूत, मृगया, मद्यपान, वाक्यपारुष्य, दण्डपारुष्य, वृथा द्रव्य व्यय आख्यानि सप्त राजदूषणानि त्यक्त्वा सुखं जीव इत्यर्थः श्लोकस्य। एकया द्वे विनिश्चित्य त्रींश्च चतुर्भिः वशे कुरु, पञ्च जित्वा विदित्वा षट् सप्त हित्वा सुखी भव इति अयं श्लोकः वर्तते। तस्य तात्पर्यं बहु चमत्कारः श्लोकः, मह्यं बहु रोचते एषः श्लोकः। अग्रे गच्छामः। एकस्वादु न भुञ्जीत, एकश्च अर्थान् न चिन्तयेत्, एको न गच्छेत् अध्वानं, नैकः सुप्तेषु जागृयात्। अन्वयः एकः स्वादु न भुञ्जीत च, एकः अर्थान् न चिन्तयेत्, एकः अध्वानं न गच्छेत्, एकः सुप्तेषु न जागृयात्। अत्र ज्ञातव्यः अंशः कः इत्युक्ते अन्यैः सह
कदा वर्तितव्यं, कथं वर्तितव्यं, क्षम्यतां, कथं वर्तितव्यं नाम संयुक्ताः कदा भवेम, एकाकिनः कदा भवेम इति अस्मिन् श्लोके वर्ण्यते। एकः स्वादु न भुञ्जीत नाम अन्यैः सह भोक्तव्यम् इति अत्र विदुरः वदति। न केवलं भोजनविषये अपि च धनस्य विषये दानमपि करणीयं, सर्वमपि धनम् अस्माकं कृते इति न चिन्तनीयम्। अपि च यदि मुख्याः विषयाः सन्ति तेषां विषये निर्णयः स्वीकर्तव्यः चेत् अन्यैः मित्रैः अथवा श्रेयोभिलाषिभिः सह चर्चा करणीया, स्वयमेव निर्णयः न कर्तव्यः इति। अपि च एकाकी प्रयाणं न कुर्यात्। पुनः यदि गृहे सर्वे सुप्ताः भवन्ति तदा न जागृयात् इति विदुरः बोधयति। एकः स्वादु न भुञ्जीत, एकश्च अर्थान् न चिन्तयेत्, एको न गच्छेत् अध्वानं, नैकः सुप्तेषु जागृयात् इति। अग्रे अत्र श्लोकद्वयं मया दत्तं, द्वयमपि सङ्गच्छतः इच्छतः। एकः क्षमावतां दोषो द्वितीयो नोपपद्यते, यदेनं क्षमया युक्तम् अशक्तं मन्यते जनः। सो अस्य दोषो न मन्तव्यः, क्षमा हि परमं बलं, क्षमा गुणो हि अशक्तानां, शक्तानां भूषणं क्षमा। प्रथमश्लोकस्य अन्वयः, क्षमावताम् एकः दोषः उपपद्यते, द्वितीयः न, यत् क्षमया युक्तं येनं जनः अशक्तं मन्यते। द्वितीयश्लोकस्य अन्वयः अध्याहारः, परन्तु अस्य सः दोषः इति न मन्तव्यः, हि क्षमा परमं बलं, हि अशक्तानां क्षमा गुणः, शक्तानां क्षमा भूषणम्। लोके यः क्षमां दर्शयति, क्षमा नाम हू इस् फर्गिविङ्ग्, तस्मिन् विषये जनाः किं चिन्तयन्ति इत्युक्ते सः असमर्थः इति चिन्तयन्ति। द वन् हू फर्गिव्स् ही इस् पर्सीव्ड् टु बी वीक्। सः एव दोषः क्षमावताम्, अन्यः दोषः नास्ति एव। किन्तु क्षमा तु दोषः नास्ति। Forgiveness by itself is not a dosha. Others' perception is the only dosha. Right? अतः सः दोषः इति न मन्तव्यः क्षमावतां। क्षमा तु असमर्थानां गुणः। यदि असमर्थः अस्ति चेत् क्षमा दर्शनीया एव भवति, यतोहि सः असमर्थः इति कारणात्। किन्तु समर्थानां तु क्षमा भूषणं वर्तते। So forgiveness is the virtue of the weak, but for the strong it is an ornament, bhushanam iti बहु सुन्दरतया श्लोकद्वये विदुरेण उक्तं वर्तते क्षमा विषये। अग्रे क्षमा वशीकृतिर्लोके क्षमया किं न साध्यते, शान्तिखड्गः करे यस्य किं करिष्यति दुर्जनः। अन्वयः पश्यामः। लोके क्षमा वशीकृतिः, क्षमया किं न साध्यते, यस्य करे शान्तिखड्गः अस्ति तस्य अजाहारः, दुर्जनः किं करिष्यति। पश्यन्तु, लोके तावत् क्षमा तु वशीकरणमन्त्रः एव। यान् कानपि क्षमया वशीकर्तुं शक्यते एव। अपि च क्षमया सर्वाणि कार्याणि अपि सिद्ध्यन्ति। क्षमया असाध्यं कार्यं किमपि नास्ति इति अत्र विदुरः वदति। यः शान्तिखड्गं धरति तं दुर्जनाः किं कर्तुं शक्नुवन्ति, किमपि कर्तुं न शक्नुवन्ति इत्यर्थः। अतः क्षमा आवश्यकी इति अस्य श्लोकस्य तात्पर्यम्।
एको धर्मः परं श्रेयः क्षमता शान्तिरुत्तमा विद्येका परमा तृप्तिर् अहिंसैका सुखावः। अन्वयः धर्मः एव परं श्रेयः क्षमा एका उत्तमा शान्तिः विद्या एका परमा तृप्तिः एका अहिंसा सुखावहः। अस्मिन् श्लोके यानि वस्तवः हितप्रदायिनः सन्ति इदानीम् उच्यमानमस्ति। अत्र धर्मः श्रेयस्करः, तितीक्षा शान्तिप्रदा, विद्या तृप्तिप्रदा, अहिंसा सुखप्रदा इति अत्र वर्णयति विदुरः। श्रेयः नाम शाश्वतसुखमिति। अत्र श्रेयः प्रेयः इति द्वयं वर्तते किल, वयं जानीमः। प्रायः भवन्तः जानन्ति। श्रेयः नाम शाश्वतसुखमिति, प्रेयः नाम तत्कालसुखम्। अतः धर्मः शाश्वतसुखं ददाति। शान्तेः हेतुः तु क्षमा, क्षमाप्रदानेन शान्तिः लभ्यते। विद्या तृप्तिं ददाति, अहिंसा सुखं ददाति इति अस्य श्लोकस्य तात्पर्यम्। उत्तमः श्लोकः। पुनः पठामः। एको धर्मः परं श्रेयः क्षमता शान्तिरुत्तमा विद्येका परमा तृप्तिर् अहिंसैका सुखावहः इति। अग्रे गच्छामः। द्वे कर्मणि नरः कुर्वन् अस्मिन् लोके विरोचते अब्रुवन् परुषं किञ्चित् असतो अनर्चयन् तथा। अन्वयः द्वे कर्मणि कुर्वन् नरः अस्मिन् लोके विरोचते किञ्चित् परुषम् अनब्रुवन् तथा असतः अनर्चयन्। अस्मिन् श्लोके सुगुणद्वयम् उच्यमानमस्ति। अन्यान् प्रति परुषवाक्यं न वक्तव्यम्, अपि च दुर्जनानां सेवा न कर्तव्या इति। यस्य पुरुषस्य एतत् सुगुणद्वयं वर्तते सः लोके शोभते इत्यर्थः। सत्यं किल एतत्। यदि अन्यैः सह वाग्युद्धं न कुर्मः, अन्यान् अकारणं न निन्दयामः, तर्हि अस्माकं मनश्शान्तिः नष्टा न भवति। दुर्जनानां सेवया पापाचरणमेव भवति, पुण्याचरणं कुतः। अतः तेभ्यः दुर्जनेभ्यः दूरे स्थातव्यम्। एवं कुर्मः चेत् लोके निन्दार्हः एव भवामः। यदि एतत् कार्यद्वयं नाम परुषवाक्यभाषणं दुर्जनानां सेवा न कुर्मः तर्हि लोकपूज्याः भवामः। अस्य श्लोकस्य तात्पर्यं तदेव। एतत् द्वयं करणीयम् इति। अग्रे द्वावेव न विराजेते विपरीतेन कर्मणा गृहस्थश्च निरारम्भः कार्यवांश्चैव भिक्षुकः। अन्वयः निरारम्भः च गृहस्थः कार्यवांश्चैव भिक्षुकः द्वौ एव विपरीतेन कर्मणा न विराजेते। इदानीं कौ द्वौ न शोभेते इति वदति विदुरः। पूर्वं किं कृतं चेत् शोभते इति उक्तम्। इदानीं कौ द्वौ न शोभेते, कानि कार्याणि कृतानि चेत् तौ द्वौ न शोभेते इति विदुरः अस्मिन् श्लोके वदति।
किमपि कार्यम् अकुर्वन् उदासीनः गृहस्थः गृहस्थः तु सर्वदा कर्म करणीयमेव भवति। सर्वाणि कार्याणि गृहस्थः करोति एव, अथवा तस्य कर्तव्यं वर्तते गृहकार्याणि सर्वाणि सः कुर्यात् इति। अतः किमपि कार्यम् अकुर्वन् उदासीनः अस्ति चेत् गृहस्थः सः न शोभते। अपि च कर्मसु सदा निरतः सन्यासी न शोभते। सन्यासिना कर्मत्यागः करणीयः। सदा कर्मसु एव निरतः चेत् सः सन्यासी भवितुमेव नार्हति। सः किं कुर्यात् इत्युक्ते चिन्तन ध्यान मननेषु एव निरतः भवेत्, न तु लोकव्यवहारेषु। तादृश आचरणं तस्य कृते शोभस्करमपि नास्ति। एवं करोति चेत् सः सन्यासी न शोभते। तद्विरुद्धः तु गृहस्थः कार्येषु निरतः भवेत्, सः कर्तव्यनिष्ठः भूत्वा कर्माचरणं कुर्यात् इति। यदि न कुर्यात् तर्हि सः न शोभते। इत्युक्ते स्व आश्रमधर्मः न त्यक्तव्यः इति आहत्य अत्र अभिप्रायः वर्तते। द्वाविमौ पुरुषौ राजन् स्वर्गस्योपरि तिष्ठतः प्रभुश्च क्षमया युक्तो दरिद्रश्च प्रधानवान्। पूर्वस्मिन् श्लोके कौ द्वौ शोभेते इति दत्तं वर्तते। अस्मिन् श्लोके कौ द्वौ स्वर्गलोके अपि पूजार्ह भवतः इति वदन् अस्ति विदुरः। आदौ अन्वयः पश्यामः। हे राजन्, प्रभुश्च क्षमया युक्तः दरिद्रश्च प्रधानवान् इमौ द्वौ पुरुषौ स्वर्गस्य उपरि तिष्ठतः। नाम यः समर्थः अपि सन् क्षमया युक्तः भवति, नाम अत्र धर्मराजः एव, सः समर्थः अपि क्षमया युक्तः, तादृशः पुरुषः इति। पुनः निर्धनः भूत्वा अपि यः धनम् अथवा दानं करोति, सः अपि इमौ द्वौ पुरुषौ स्वर्गादपि ऊर्ध्वस्थाने तिष्ठतः इति अस्य श्लोकस्य तात्पर्यम्। द्वाविमौ पुरुषौ राजन् स्वर्गस्योपरि तिष्ठतः प्रभुश्च क्षमया युक्तो दरिद्रश्च प्रधानवान्। क्षमया युक्तः पुरुषः, दरिद्रः अपि प्रधानवान्, एतौ द्वौ स्वर्गस्य उपरि तिष्ठतः इति अस्य श्लोकस्य तात्पर्यम्। अग्रिमः श्लोकः न्यायागतस्य द्रव्यस्य बोद्धव्यौ द्वावतिक्रमौ अपात्रे प्रतिपत्तिश्च पात्रे च अप्रतिपादनम्। अन्वयः न्यायागतस्य द्रव्यस्य द्वौ अतिक्रमौ बोद्धव्यौ अपात्रे प्रतिपत्तिः च पात्रे अप्रतिपादनम् च इति अन्वयः। अत्र अस्मिन् श्लोके धनस्य विषये उच्यमानमस्ति। यद्यपि न्यायेन मार्गेण धनम् आर्जितमस्ति, तथापि तस्य द्वौ दुरुपयोगौ भवतः इति। कौ द्वौ इत्युक्ते एकः अपात्रदानं, नाम अपात्रस्य कृते धनस्य दानं। वयं साधारणतया यथा मार्गे गच्छामः तथा बहवः याचकाः दृश्यन्ते तत्र मार्गे। वयम् अनालोच्य एव तेषां कृते धनं दद्मः। ते पात्राः वा न वा इति अनालोच्य एव वयं धनं दास्यामः। तेषु बहवः सम्यक् एव दृश्यन्ते, शरीरे विकाराः एव न दृश्यन्ते, कार्याणि कर्तुं तु समर्थाः इव दृश्यन्ते।
तेषां कृते धनं किमर्थं दातव्यं? दत्तेन धनेन ते सुरापानमेव कुर्वन्ति। तथा अस्माकं धनस्य का गतिः भवेत्? निरर्थकं जातं किल। एषः एकः दुरुपयोगः धनस्य। अन्यः तु पात्रे अदानं, नाम अस्माकं गृहे कर्मकराः भवन्ति, ते निर्धनाः। मोस्ट ऑफ देम कैनॉट मेक देयर बोदन्स मीट इति वयं जानीमः। किन्तु वयं किं कुर्मः? एकं दिनं ते न आगच्छन्ति चेत् तस्य दिनस्य वेतनं न दद्मः, सैलरी कट् इति। अपि च पूजां कारयितुम् अस्माकं गृहं प्रति ब्राह्मणाः आगच्छन्ति, तैः सह मूल्यचर्चा क्रियते अस्माभिः, एतावत् धनमेव दास्यामः इति। नाम अत्र ये पात्राः सन्ति तेभ्यः अदानम् इति अन्यः दोषः। एकः दोषः तु अपात्रदानम्, अन्यः दोषः तु पात्रे अदानम्। एवं न्यायमार्गार्जितस्य धनस्य द्वौ दुरुपयोगौ भवतः इति विदुरः अस्मिन् श्लोके वर्णयति। अग्रे गच्छामः। द्वावंभसि निवेष्टव्यौ गले बद्ध्वा दृढं शिलां धनवन्तम् अदातारं दरिद्रं च अतपस्विनम्। अन्वयः पश्यामः चेत् गले दृढां शिलां बद्ध्वा अदातारं धनवन्तम् अतपस्विनं दरिद्रञ्च द्वौ अंभसि निवेष्टव्यौ इति। अस्मिन् श्लोके कीदृशौ जीवितुम् अनर्हौ इति वदति विदुरः। एकः तु धनवान् किन्तु अदाता, नाम यस्य समीपे भूरि धनं वर्तते तथापि अन्येभ्यः पात्रेभ्यः किञ्चिदपि न ददाति। पूर्वस्मिन् श्लोके अस्माभिः ज्ञातं द्वौ अतिक्रमौ वर्तेते धनस्य, न्यायार्जितस्य धनस्य इति। एकः तु अपात्रे दानं, द्वितीयं तु पात्रे अदानम्। अतः पात्रेभ्यः धनं दातव्यमेव। यदि भूरिधनम् अस्ति चेदपि पात्रेभ्यः किञ्चिदपि न ददाति, सः जीवितुं नार्हति। तादृशः तु एकः। अन्यः निर्धनः पुनः अतपस्वी। निर्धनः चेदपि अतपस्वी, नाम यः धनं नास्ति चेदपि तपः न आचरति, सः अपि जीवितुं नार्हति। अत्र तपः नाम प्रयत्नः। प्रयत्नशीलः भूत्वा धनार्जनं करणीयमेव। तूष्णीं तिष्ठति चेत् कुतः याति धनं? सुप्तस्य सिंहस्य मुखे न प्रविशन्ति किल मृगाः। उद्यमः तु कर्तव्यः एव। अतः एतादृशान् जनान्, ये धनमस्ति चेदपि न ददति, ये निर्धनाः चेदपि प्रयत्नं न कुर्वन्ति, तादृशाः जनाः गले दृढां शिलां बद्ध्वा समुद्रे प्रक्षेपणीयाः। अत्र दृढाशिला किमर्थम् इत्युक्ते ते पुनः उपरि न आगच्छेयुः इति कृत्वा। किमर्थं ते पुनः उपरि न आगच्छेयुः इत्युक्ते लोके तादृशानां जनानाम् उपयोगः एव नास्ति इति कृत्वा तौ समुद्रौ निवेष्टव्यौ, तौ जीवितं न अर्हतः तादृशौ द्वौ इति। यस्य समीपे धनमस्ति चेदपि न ददाति, यस्य समीपे धनं नास्ति चेदपि यत्नः न करोति, तादृशौ द्वौ अपि अंबसि निवेष्टव्यौ इति कोपेन वदति विदुरः। अयम् उत्तमः श्लोकः, मह्यम् एषः अपि बहु रोचते। अस्तु, अग्रे गच्छामः।
त्रयोपायाः मनुष्याणां श्रूयन्ते भरतर्षभ कनीयान् मध्यमः श्रेष्ठः इति वेदविदो विदुः। अन्वयः पश्यामः चेत् भरतर्षभ मनुष्याणां कनीयान् मध्यमः श्रेष्ठः इति त्रयः उपायाः श्रूयन्ते इति वेदविदः विदुः। अस्मिन् श्लोके राजनीतिः उच्यते। लोके यत्किमपि कार्यं स्वीक्रियते चेदपि तत् साधयितुं सदा त्रयः उपायाः विद्यन्ते इति शास्त्रे दत्तमस्ति। ते के? अधमः, मध्यमः, उत्तमः इति। वयं जानीमः कार्यं साधयितुं साम दान भेद दण्डोपायाः वर्तन्ते इति। सर्वेषाम् उत्कृष्टः उपायः तु सामः एव। दानभेदौ तु मध्यमौ उपायौ, दण्डः तु अधमः उपायः इति वदन्ति शास्त्रकाराः। आदौ तु सामः एव कर्तव्यः, तेन यदि कार्यं न सिद्ध्यति तर्हि एव दानभेदौ उपयोक्तौ। युद्धं तु अनिवार्यम् अस्ति चेदेव कर्तव्यम् इति अत्र अभिप्रायः। अतः सामः तु उत्तम उपायः, दानभेदौ तु मध्यम उपायौ, दण्डः तु अधमः उपायः इति आहत्य अभिप्रायः वर्तते। अग्रे हरणं च परस्वानां परदाराभिमर्शनं सुहृदश्च परित्यागः त्रयोदोषाः क्षयावहाः। अन्वयः परस्वानां च हरणं परदाराभिमर्शनं च सुहृदः परित्यागः इमे त्रयः दोषाः क्षयावहाः भवन्ति। अत्र अस्मिन् श्लोके ये दोषाः मनुष्यान् नाशयन्ति इति उच्यमानः अस्ति। के ते? परकीयधनानाम् अपहरणं, परस्त्रीव्यामोहः, मित्रस्य परित्यागः नाम मित्रं प्रति विश्वासघातः। एते त्रयः दोषाः विनाशहेतवः इति विदुरः वदति अस्मिन् श्लोके। अग्रे त्रिविधं नरकस्येदं द्वारं नाशनमात्मनः कामस्तथा लोभ तस्मादेतत्त्रयं त्यजेत्। अन्वयः कामः, क्रोधः तथा लोभः इदं त्रिविधम् आत्मनः नाशनं नरकस्य द्वारं तस्मात् एतत्त्रयं त्यजेत् इति अन्वयः। अस्मिन् श्लोके नरकहेतवः के इति उच्यन्ते। कामः, क्रोधः, लोभः च एते त्रयः अपि आत्मानं नाशयन्ति अपि च नरकं प्रति नयन्ति। अतः एतत्त्रयं त्यजेत् इति विदुरः वदति अस्मिन् श्लोके। सुलभमेव तत्र। अग्रिमश्लोकः षड्दोषाः पुरुषेनेह हातव्याः भूतिमिच्छता निद्रा तन्द्रा भयं क्रोधः आलस्यं दीर्घसूत्रता। एषः अपि उत्तमः श्लोकः। के त्यक्तव्याः अंशाः इति अस्मिन् श्लोके वर्तते। ये भूतिकामाः वर्तन्ते नाम ये ऐश्वर्यम् इच्छन्ति नाम दोस् हू वाण्ट् टु बी सक्सेस्फुल्, ये जीवने किमपि साधयितुम् इच्छन्ति तैः त्यक्तव्याः दोषाः के इति अस्मिन् श्लोके
दृश्यन्ते। ते के? निद्रा, तन्द्रा, भयं, क्रोधः, आलस्यं, दीर्घसूत्रता। एते षड्दोषाः त्यक्तव्याः। निद्रा नाम स्लीप्। निद्रा त्यक्तव्या इत्युक्ते सर्वदा निद्रा न करणीया इति न। यावती आवश्यकी तावती निद्रा तु करणीया एव। तन्द्रा नाम स्लगिश्नेस्। तेलुगुभाषायां वदामः चेत् कुनिकिपाटु इति। सा अपि त्यक्तव्या। भयं पुनः नाम फियर्। अत्र फियर् इत्युक्ते फियर् आफ् लूसिङ्ग् इति। यत्किमपि कार्यं कर्तुम् उद्युक्तः भवामः चेत् तत् कार्यं साधयितुं शक्यते वा न वा इति भयः मास्तु। तादृशः भयः त्यक्तव्यः। अग्रे गन्तव्यः एव। क्रोधः इत्युक्ते एङ्गर्। नाम यथा कार्यं न सिद्ध्यति तथा क्रोधः एव जायते। अत्र स्वकृतः अपराधः कः, किमर्थं कार्यं परिपूर्णं न जातम् इति विमर्शः करणीया। तादृशः विमर्शः न कुर्वन्ति एव जनाः। नाम इंट्रोस्पेक्षन् करणीयं किल। क्रोधेन किं भवति? अतः क्रोधः त्यक्तव्यः, विमर्शा करणीया। पुनः आलस्यम् अपि त्यक्तव्यम्। आलस्यं नाम लेजिनेस् इति। अपि च दीर्घसूत्रता अपि त्यक्तव्या। दीर्घसूत्रता इत्युक्ते मन्दसूत्रता नाम प्रोक्रास्टिनेशन् इति। श्वः करिष्यामि अथवा परश्वः करिष्यामि इति रीत्या दीर्घसूत्रता मास्तु। यदि श्वः कर्तव्यं कार्यमस्ति चेत् अद्य एव कर्तव्यम्, अद्य कर्तव्यं कार्यमस्ति चेत् इदानीमेव कर्तव्यम् इति। अतः प्रोक्रास्टिनेशन् मास्तु, दीर्घसूत्रता मास्तु इति। एते गुणाः त्यक्तव्याः। मुख्यतया विद्यार्थिभिः एते अंशाः ज्ञातव्याः। एते षड्दोषाः सर्वैः त्यक्तव्याः एव, किन्तु विद्यार्थिभिः तु त्यक्तव्याः एव। यदि ते किमपि जीवने साधयितुम् इच्छन्ति एते दोषाः त्यक्तव्याः। ते के? पुनः निद्रा, तन्द्रा, भयं, क्रोधः, आलस्यं, दीर्घसूत्रता। एते षड्दोषाः त्यक्तव्याः इति आहत्य विदुरः सम्यक् रीत्या उपदेशं करोति अस्मिन् श्लोके। अस्तु, कालातीतः इति कृत्वा अत्र एव समापयामि। मङ्गलाचरणं कृत्वा समापयामि। अग्रिमकक्षायाम् अन्यान् श्लोकान् वयं पश्यामः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः। धन्यवादाः।